अश्रान्तं परतन्त्रितः पशुपतिः त्वन्मन्दः साकुरैः श्रीकामाक्षि तदीयवर्णसमतः संगेन शङ्कामहे इन्दुं नाकधुनीं च शेखरयते मालां च धत्तेन वैः वैकुण्ठैरवकुण्ठनं च कुरुते धूली च यैर्भास्मनैः श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलता नवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलति प्रियस्य वदना लोके समाभाषणे श्लक्ष्णे कुड्मलति प्ररूढपुलके चाश्लेषणे फुल्लति किं त्रये श्रोतसमम्बिके परिणतं श्रोतश्चतुर्थं नवं पेयोषस्य समस्ततापहरणं किं वा द्वितीयं वपुः किंसित्त्वनिकटं गिरो मधुरिमा भ्यासाय गव्यं पयः श्रीकाञ्चीपुरनायक प्रियतमे मन्दस्मितं तावकं भूषा वक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवे विभ्रमसंतते पशुपतेः सौधीदृशां पारणा जीवातुर्मदनश्रियः शशिरुचेः उच्चाटनी देवता श्रीकामाक्षि गिराम भूमिमयते हासप्रभामञ्जरी सूतिश्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपाथो निधेः वाटी काचन कौसुमी मधुरिमा स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः श्रीकामाक्षि विसृत्वरा इव करा हासाकुरास्ते हठात् आलोकेन निहन्युरन्धतमसः तोमस्य मे सन्ततिम् उत्तुङ्गस्तनमण्डलस्य विलसत् लावण्यलीलानटी रङ्गस्य स्फुटमूर्ध्वसी मणिमुहुः प्राकाश्यमभ्येयुषी श्रीकामाक्षि तव स्मितद्युतिततिः बिम्भोष्टकान्त्याङ्कुरैः चित्रा विद्रुममुद्रिका वितनुते मौक्तिम्बितानश्रियं स्वाभाव्य तव वक्त्रमेव ललितं सन्तोषसम्पादनं शम्भो किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम् अम्भोजं स्वत एव सर्वजगतां चक्षुप्रियं भावुकं कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते पुम्भिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मलं लब्ध्वा कर्मलयं च निर्मलतमां कीर्तिं लभन्ते तरां मुक्तिं पक्ष्मलयन्ति निर्मलतमां यत्तावका सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन् इन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन्
हिंसन संस्मृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम् क्षेपी यक्षपयन्तु कल्मषभयान् अस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षिरोचिष्णवः पीडाकर्मठकर्मघर्मसमय व्यापारतापानल श्रीपातानवहर्षवर्षणसुधा स्रोतस्विनीशीकराः श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरी कलयते भक्तात्मनां प्रातिभं दौर्गत्यप्रसरास्तमपटलिका साधर्म्यमाबिभ्रते सर्वं कैरवसाहचर्यपदवी रीत्या विधत्ते परम् मन्दारादिषु मन्मथारिमहिषी प्राकाश्यरीतिं निजा कादाचित् कतया विशङ्क्य बहुशो वैषद्यमुद्रागुणः श्रीकामाक्षि तदीयसङ्गमकला मन्दी भवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासना वासना इन्धाने भववीतिहोत्र निवहे कर्मौघचण्डानिल प्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः भाषाया रसनाग्रखेलनजुषः शृङ्गारमुद्रा सखी लीला जातरते सुखेन नियम स्नानाय मेनात्मजे श्रीकामाक्षि सुधामयीव शिशिर स्रोतस्विनी तावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ते मधुरस्मिता मरधुनी कल्लोलजालेषु ते नैरन्तर्यमुपेत्य मन्मथमरुः लोलेषु येषु स्फुटं प्रेमेधुन् प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः चेतक्षीरपयोधि मन्मथचलाद् रागाख्यमन्थाचल क्षोभव्यापृतिसम्भवां जननिते मन्दस्मितश्रीसुधां स्वादं स्वादमुदितकौतुकरसा नेत्रत्रयीशाङ्करी श्रीकामाक्षि निरन्तरं परिणमत् आनन्दवीचीमयी आलोके तव पञ्चसायकरिपोः उद्धामकौतूहल प्रेङ्खन्मारुतघट्टन प्रचलिताद् आनन्ददुग्धाम्बुधेः काचिद्वीचिरुदञ्चति प्रतिनवा संवित् प्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा सूक्तिशीलयते किमिद्रितनये मन्दस्मिता ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेनु मन्दस्मितम् इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमी श्रीकामाक्षि न पारमार्थ्यसरणी स्फूर्तौ निधत्ते पदम् क्रीडालोलकृपा सरोरुहमुखी सौधाङ्गणेभ्यः कवी श्रेणी वाक्परिपाटिका मृतझरी
सूति गृहेभ्य शिवे निर्वाणाकुर सार्वभौम पदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञ मंदहसित ज्योतिष्कणेभ्यो नमः। आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं सनियतं लब्ध्वा कटाक्षच्छविं कामाक्ष्या मृदुलस्मितां शूलहरी ज्योत्स्नावयस्यान्विता आरोहत्यपवर्गसौधवलभी आनन्दवीचीमयी इमां पञ्चशतीं यस्तु नित्यं भक्तियुतः पठेत् श्रीकामाक्षि भवे तस्य प्रसन्ना च वरप्रदा श्रीकाञ्चीनगरी कामकोटिपीठाधिपप्रभुः जीया जगद्गुरुः सैषश्रीमूकेन्द्रसरस्वती इति श्रीमूककविसार्वभौमकृतौ पञ्चशत्यां मन्दस्मितशतकं सम्पूर्णं। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।